वनमाली शंखी गदीशाङ्गी शङ्खीचक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशाङ्गी शंखी चक्री चनंदकी, भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानामशेषेणः प्रकीर्तितं य इदम् शृणुयात् नित्यम् यश्चापि परिकीर्तयेत् नाशुभम् प्राप्नुयात् किञ्चित् सोमुद्रेः च मानवः वेदान्तगो ब्राह्मणस्यात् क्षत्रियो विजयी भवेत्

यशः प्राप्नोति विपुलम् ज्ञातिप्राधान्यमेव च अचलान् श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयम् क्वचिदाप्नोति वीर्यम् तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्थमुच्यते रोगात् बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यम् भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवः परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न क्वचित जन्म मृत्यु जरा व्याधि भयम नैवोपजायते इमं स्तवम श्रद्धा भक्ति समन्वितः युज्येतात्म सुख शांति श्री धृति स्मृति कीर्ति न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे यौ स चंद्रार्क खन्दिशोभूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वम् जगद्वशे जगद्वशेवर्ततेडम् कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिस्तत्वम् तेजोबलम् धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमारचार आचार प्रभमो धर्मो धर्मस्य प्रभुरक्षि ऋष्य पितरो महाभूतानि धातवः जंगमा जंगमं चेदम जगन्नायणोद योगो ज्ञानं तथा सांख्यं। विद्या विद्याशिलकर्म कर्मच वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतम् पृथग्भूतान्यनेकषः त्रीलोकान् व्याप्यभूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुष श्रेयः प्राप्तुम् सुखानि च विश्वेश्वरमचम् देवम् जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नम इति अर्जुन उवाच पद्मपत्रविशाला पद्मनाभः स्तुत एव न संशय ॐ नम इति व्यासौ उवाच वासनाद् वासुदेवस्य ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेवनमोऽस्तु ते श्रीवासुदेवनमोऽस्तु ते ॐ नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पंडित श्रोतमच्छाम्य हम प्रभो ईश्वर उवाच श्रीराम राम, राम रामेति रमे रामे मनोरमे सहस्रनाम तत्ल्यम नाम रमे रामे मनोरमे सहस्रनाम राम नाम वरानने श्रीरामनाम वरानन ॐ न मैकी ब्रह्मोवाच नमोऽस्पनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुपाहवे सहस्रनामे पुरुषाय शाश्वते सहस्रकोट्युगधारिणे नमः सहस्रकोट्युगधारिणे ॐ योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा भूतिर्ध्रुवानीतिर्म श्रीभगवानुवाच अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम् स्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रम् सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै वैयासिक्यामानुशासनिकपर्वाणि श्रीभीष्मयुधिष्ठिरसंवादे श्रीविष्णुसहस्रनामस्तोत्रम् सम्पूर्णम्